नमो महत्यः महदिदं न प्रमोदस्थानम् आदि सोम मंगल बुध एतानि पदानि उपयुज्य दत्तात्रेय स्तुतिं श्लोक रूपेण कुर्वन्तु महदिदं न प्रमोदस्थानम् इति विज्ञानिनां विस्तृतकीर्तीनां विमलचरित्राणां विदुषां तत्र भवतां भवतां अद्य सहस्रावधानक्रतु महोत्सवसन्दर्भे युष्मदीयानां महनीयानां सन्दर्शनं भाग्यं संवृत्तमिति अनेन प्रसङ्गरूपेण प्रकटयामि प्रमोदं श्लोकं तद्वि सभाध्यक्ष श्रीमन् सदय हृदया हे सहृदया सुशीला हे बाला ननु सुगुणजालाश्च सुहृदः मदीयां विज्ञप्तिं विनयमधुरां विस्तृतहितां शृणुध्वं सश्रद्धं ननु विरचयाम्यञ्जलिपुटम् अवधानिनः नमांसि आदि सोम मंगल बुध एतानि पदानि उपयुज्य दत्तात्रेय स्तुतिं वर्णयन्तु आदित्य सोमनयनम् आदित्य सोमनयनम् आदित्यसोमनयनं महिमाभिभूतम् आदित्यसोमनयनं महिमाभिभूतम् शूलं च दिव्यडमरुं प्रसभं दधानं शूलं च दिव्यडमरुं प्रसभं दधानं लोकैकमङ्गलतनुं विदधत्त्रिमूर्तिं लोकैकमङ्गलतनुं विदधत्त्रिमूर्तिं दत्तप्रभुं च प्रणमामि बुधैकसेव्यं मल्ली ఒకసారి ఆదిత్య సోమనయనం మహిమాభిభూతం शूलं च दिव्यडमरुं प्रसभं दधानं लोकैकमङ्गलतनुं विदधत्त्रिमूर्तिं विदधत्त्रिमूर्तिं अक्कड चिन्न श्लेषं उन्नदि विदधत्त्रिमूर्तिं विदधत्त्रिमूर्तिं लोकैकमङ्गलतनुं विदधत्त्रिमूर्तिं दत्तप्रभुं च प्रणमामि बुधैकसेव्यं महान् मे सन्तोषसमजनि भवतु